धन्यवादः। ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्री जगन्नाथो मद्गुरु श्री जगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ओम शांति शांति शांति। तर्हि अद्य बहुव्रीहि समासस्य पाठः। अयं षष्ठः पाठः अस्माकं व्याकरणग्रन्थे। अस्य पठनम् अद्य कुर्मः। प्रायः समासे अस्मिन् अन्यपदार्थस्य प्राधान्यं भवति। अयं समासः च द्विधा विभक्तः द्विप्रकारकः अयं समासः। समानाधिकरणः व्यधिकरणश्चेति। समानाधिकरणः नाम विग्रहवाक्ये यदि पदानां विभक्तिः समाना भवति तर्हि सः समानाधिकरणः इति उच्यते। यदि विग्रहवाक्ये पदानां विभक्तिः भिन्ना भवति तर्हि सः व्यधिकरणः इति उच्यते। समानाधिकरणः व्यधिकरणः इति बहुव्रीहि समासः द्विधा विभक्तः वर्तते। विग्रहवाक्ये समास घटकानां पदानां विभक्तिः समाना यदा भवति तदा समानाधिकरण बहुव्रीहिः। अयं प्रथमः प्रकारः। यदा विग्रहवाक्ये समास घटकानां पदानां विभक्तिः भिन्ना भवति तदा व्यधिकरण बहुव्रीहिः इति उच्यते। महोदय घटक इत्युक्ते किम्? that which makes up ಅಂದ್ರೆ parts ಅಂತ ಅರ್ಥ ಮಾಡ್ಕೋಬಹುದು. ಸಮಾಸ ಘಟಕಾನಾಂ ಪದಾನಾಂ the parts of the samasa iti. विग्रहवाक्यम् ओके ओके। हा विग्रहवाक्ये बहूनि पदानि भवन्ति किल इति। इदानीं भिन्नरीत्या अपि अत्र बहुव्रीहि समासस्य भेदः उच्यते। समस्तपदे यदि समस्तपदे द्वे एव पदे स्तः तर्हि द्विपद बहुव्रीहिः इति उच्यते। यथा चक्रपाणिः। इदानीं समस्तपदे पदद्वयम् अस्ति। चक्रपाणि इति पदद्वयं तत्र श्रूयते। एतादृशः द्विपद बहुव्रीहिः इति उच्यते। कदाचित् समस्तपदे बहूनि पदानि भवन्ति तदा बहुपद बहुव्रीहिः इति व्यवह्रियते। तर्हि द्विपद बहुव्रीहिः इति एकः प्रकारः, बहुपद बहुव्रीहिः इति अन्यप्रकारः। इदानीं इतोपि कश्चन अंशः अस्माभिः अत्र ज्ञेयः। अत्र सर्वत्र समस्तपदम् अत्र नाम बहुव्रीहि समास संदर्भे सर्वत्र नाम सर्वेषु प्रसंगेषु बहुव्रीहि समास प्रसंगे समस्तपदं विशेषणम् एव भवति। अन्य पदार्थः एव विशेष्यं भवति। चक्रपाणिः चक्रपाणिः इति विशेषणं पदं। कस्य पदस्य विशेषणं? विष्णुपदस्य विशेषणं। तर्हि विशेष्यं अन्यपदार्थः एव विशेष्यं। बहुव्रीहि घटितपदं विशेषणं भवति। चक्रपाणिः इति विशेषणं पदं भवति। अतः समस्तपदस्य लिङ्गं वचनं च अन्यपदस्य अनुगुणं भवति इति ध्येयम्। इदानीं विष्णुः इति पुल्लिङ्गपदमस्ति। चक्रपाणिः इति अस्य पुल्लिङ्गशब्दस्य विष्णुपदस्य विशेषणम् अस्ति। अतः अत्र चक्रपाणिः विष्णुः। विष्णुः पुल्लिङ्गं
पदमस्ति, विष्णुः विशेष्यम् अस्ति, विशेष्यस्य लिङ्गं पुल्लिङ्गम् अस्ति, तर्हि विशेषणस्य अपि लिङ्गं समानम् एव भवेत्। यतोहि एषा कारिका अस्ति, यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य। ततः चक्रपाणिः इति पदमपि पुल्लिङ्गपदमेव भवति। किमर्थम् इत्युक्ते विशेष्यपदं पुल्लिङ्गे अस्ति इत्यतः विशेषणपदमपि पुल्लिङ्गपदमेव भवति। बहुव्रीहि समासे समस्तपदानि सर्वदा विशेषणपदानि एव भवन्ति। अतः लिङ्गस्य निर्णयः विशेष्यपदं ज्ञात्वा एव कर्तव्यः भवति। अत्र एतावत्पर्यन्तं कोऽपि प्रश्नः अस्ति वा? नो चेत् अग्रे गच्छामः। नास्ति महोदय, गच्छामि। अस्तु, तर्हि अग्रे सरामः। शेषः बहुव्रीहिः इति अत्र प्रथमं सूत्रम् अस्माकं पाठ्यक्रमे। वृत्तिः अधिकारः प्राग् द्वन्द्वात् इति अत्र वृत्तिवाक्यं वर्तते। इत्युक्ते इतः परं बहुव्रीहि समासः इति वक्तुम् अत्र अधिकारसूत्रं निवेशितं वर्तते। एतावत्पर्यन्तं तत्पुरुषसमासः, द्वन्द्वसमासः, अव्ययीभावसमासः इति बहुविधसमासाः चर्चिताः। तर्हि ये अवशिष्टाः, the remaining ones we will call them as bahuvrihi. So which category will come under bahuvrihi? That which is not covered under tatpurushaha, dvandvaha, avyayibhavaha. If it is not covered under the previous categories, sheshaha, remaining, bahuvrihi bhavati. This is the approach which has been taken by Panini. He has defined tatpurushaha, avyayibhavaha and dvandva samasaha, and then he says sheshaha, avashishtaha bahuvrihi bhavati iti. Ayam adhikara sutra, idam adhikara sutram asti. Ayam kaschana adhikaraha. Adhikaraha nama that which will prevail over all the subsequent sutras. That is how he has defined it. Bahuvrihi. Atra pratamam sutram asti anekam anya padarte. Anekam anya padarte. अत्र प्रथमं सूत्रमस्ति अनेकम् अन्य पदार्थे। वृत्तिवाक्यं पश्यामः। अनेकम्, अनेकम् इत्यस्य कः अर्थः? न एकम्, अनेकम्। एकम् इत्युक्ते एकमेव, सिंगुलर। अनेकम् इत्युक्ते नाट् सिंगुलर, इत्युक्ते प्लूरल। न एकम् अनेकम्। अनेकं प्रथमान्तम्, अनेकं प्रथमान्तं पदम् अन्य पदार्थे वर्तमानं वा समस्यते सः बहुव्रीहिः भवति। इत्युक्ते तत्र एकमेव पदमस्ति चेत् तत्र बहुव्रीहि समासस्य प्रसक्तिः न भवति। अनेकं पदं भवेत् इत्युक्ते इट शुड नॉट बी जस्ट वन padam, it should be more than one padam, and those padams should be in prathama vibhakti, prathamantam, prathama vibhaktyantam, and it should be indicating or referring to anya padartha. It is trying to indicate something different, so it will let go of its meaning partially and take up and trying to indicate to us a different object. तत्र बहुव्रीहि समासः भवति इति अस्य सूत्रस्य आशयः। अधुना उदाहरणानि पश्यामः। प्राप्तोदकः इति अत्र समस्तपदं पुल्लिङ्गे वर्तते। प्राप्तोदकः, प्रायः अत्र कानि कानि पदानि सन्ति? प्राप्तम् इति एकं पदमस्ति, उदकम् इति अपरं पदमस्ति। इदानीं प्राप्तम् उदकम्, उदकं नाम जलम्। उदकम् इति नपुंसकलिङ्गं पदम्। प्राप्तमुदकम् अत्रापि विशेष्य विशेषणभावः वर्तते, अतः प्राप्तम् इत्यपि नपुंसकलिङ्गे एव वर्तते। प्राप्तम् उदकं नाम we found water इति, किन्तु अत्र समस्तपदं पुल्लिङ्गे अस्ति।
अयमेव उपायः क्लू अस्ति तर्हि अत्र अवश्यं बहुव्रीहि समासः अस्ति बिकास् उदकं केनाट् बी इन् पुल्लिङ्ग उदकं हेस् टु बी नपुंसकलिङ्गम् ओन्ली सो देन् दिस् इस् अ बहुव्रीहि समासः सो इट् इस् ट्रैङ्ग् टु रेफर् टु समथिङ्ग् एल्स् तर्हि प्राप्तम् उदकं यं सः यं स्थानम् udakam praptam that place where water has been attained that place is referred to as gramah प्रायः यात्रा समये अस्माकम् अवधानं भवति पिपासा भवति अतः कुत्र जलं प्राप्येत इति अस्माकम् आशा वर्तते अहो अहो मित्राणि पश्य सः प्राप्तोदकः ग्रामः सः प्राप्तोदकः ग्रामः नदी प्रवहति कदाचित् नदी कमपि ग्रामं प्राप्नोति अन्यं ग्रामं न प्राप्नोति यतोहि नदी प्रवाहः किं नदी प्रवाहस्य मार्गः रेखावत् न भवति तत्र वक्रता भवति कदाचित् कमपि ग्रामं प्राप्नोति कदाचित् कमपि ग्रामं न प्राप्नोति तर्हि तत्र दृश्यमानः ग्रामः कीदृशः प्राप्तोदकः ग्रामः प्राप्तम् उदकं यं सः प्राप्तोदकः ग्रामः इति पुनः अत्र यम् इति द्वितीया विभक्तिः श्रूयते महोदय महोदय एतत् प्राप्तम् उदकं यं तं भवितुं शक्यते वा ग्रामम् इति खलु प्राप्तम् उदकं यं तं ग्रामम् इदानीम् अत्र आवरणे ब्राकेट्स् मध्ये ग्रामः इति पुल्लिङ्गरूपं दर्शितम् अस्ति अतः अत्र सः इत्येव विग्रहवाक्ये प्रयोगः यदि वाक्यम् एवं स्यात् लिखामि अहं सः पथिकः प्राप्तोदकं ग्रामं गच्छति इदानीं वाक्ये अत्र ग्रामम् इति द्वितीया विभक्त्यन्तं पदं तर्हि अस्य विग्रहवाक्यं कथं लेखनीयम् इत्युक्ते प्राप्तम् उदकं यं सः तम् यतोहि अत्र द्वितीया विभक्तिः दर्शनीया अतः तम् इति योजयामः आदौ प्रथमा विभक्त्यन्तं रूपं साधनीयं सः इति कथनेन प्राप्तोदकः ग्रामः इति सिद्ध्यति किन्तु अत्र तु ग्रामम् इति द्वितीया विभक्त्यन्तं श्रूयते अतः तदनन्तरं कॉमा तम् इति योजनीयम् अत्र आवरणे ग्रामः इत्येव लिखितमस्ति अतः सः इत्येव पर्याप्तम् भगिनी स्पष्टं वा आं महोदय अस्तु अस्तु काट् इट् महोदय महोदय अत्र द्वितीया विभक्तिः एव किमर्थम् उपयुज्यते इति न ज्ञातं प्राप्तोदकं यः सः इति भवति चेत् तदपि ग्रामः इति न भवति वा इदानीम् अत्र प्रश्नः अस्ति ग्रामः उदं प्राप्तवान् वा जलं ग्रामं प्राप्तवत् वा इति ग्रामः जलं प्राप्तवान् अत्र विवक्षाभेदः अस्ति इत्युक्ते प्रायः तत्र ग्रामे पूर्वं तावत् तथा मास्तु प्रायः तत्र ग्रामे जलव्यवस्था नासीत् अनन्तरं कदाचित् वृष्टिः पतिता तदनन्तरं यदा नदीजलस्य प्रवाहः अभवत् तदा नदी स्वस्य मार्गस्य रचनां स्वतः एव करोति अन्यस्य मार्गस्य आश्रयणं नदी न करोति यदा जलं प्रवहति तदा एव स्वस्य मार्गस्य निर्माणं भवति तदा सा नदी तं ग्रामं प्राप्तवती इति
अत्र आशयः। नदी ग्रामः पूर्वमासीत्, अनन्तरं नदी प्रवाहः जातः, तदा सा नदी एकमपि ग्रामं प्राप्तवती इति अत्र आशयः। अतः अत्र द्वितीया विभक्तिः। महोदय एकवारं इदानीं कन्नडभाषायाम् एतस्य विग्रहवाक्यं कन्नडभाषायां वदामः चेत् कथं भवति? प्राप्तमुदकं यं सः। ಅಮ್ಮ ಕನ್ನಡದಲ್ಲಿ ಹೇಳ್ಬೇಕಾದ್ರೆ ನಾನು ಕಷ್ಟ ಅನುಭವಿಸ್ತೀನಿ, ಬಟ್ ನಾನು ಬ್ರೋಕನ್ ಕನ್ನಡದಲ್ಲಿ ಹೇಳ್ತೀನಿ. ಯಾ ನೀರು ನದಿಗೆ, ಯಾ ನೀರು ನೀರು ಯಾ ಗ್ರಾಮಕ್ಕೆ ಸೇರಿದೆಯೋ ಆ ಗ್ರಾಮ ಇತಿ ಅರ್ಥ ಭವತಿ. ನೀರು ಗ್ರಾಮಕ್ಕೆ ಸೇರ್ಕೊಂತು ಅಂತ. ಮಹೋದಯ ನಂದು ಡೌಟ್ ಏನ್ ಗೊತ್ತಾ, ಇಲ್ಲಿ ಯಾವಾಗ್ಲೂ ವಿಗ್ರಹ ವಾಕ್ಯ ಮಾಡುವಾಗ ಯಂ ಸಹ, ಏನ ಸಹ, ಯಸ್ಯ ಸಹ, ಯಹ ಸಹ ಹಂಗ್ ಬರುತ್ತಲ್ಲ, ಅಲ್ಲಿ ವಿಭಕ್ತಿನ ನಾವ್ ಹೆಂಗ್ ಡಿಸೈಡ್ ಮಾಡ್ಬೇಕು ಅಂತ, ಅದಕ್ಕೋಸ್ಕರ ದ್ವಿತೀಯ. अत्र एकः उपायः अस्ति। इदानीं तत्पुरुषसमासे कदाचित् वयम् एकं सूत्रं पठितवन्तः। तत्र किं कानिचन पदानि लिखितानि आसन्, यत्र गत, पतित, प्राप्त, आपन्न, तत्र सर्वत्र द्वितीया विभक्तिः, द्वितीया तत्पुरुषः इति। तत् अधुना सः एव उपायः अधुना अपि अस्माभिः आश्रयणीयः। तर्हि प्राप्तपदमपि तत्र श्रावितं स्यात्, अतः अत्र द्वितीया विभक्तिः एव युक्ता वर्तते। अस्तु अस्तु, अवगतम्। इदानीं द्वितीयं पश्यामः। ऊढरतः, तस्मात् पूर्वम् अनड्वान् इत्यस्य पदस्य कः अर्थः इति एकवारं पश्यामः। अनड्वान् वृषभः इति लीलावती भगिनी उक्तवती आसीत्। ऋषभः, आम्, अहमपि तथैव अत्र लिखितवान्, किन्तु अस्तु। तर्हि ऊढरतः वृषभः, ऊढरतः वृषभः। ऊढः अत्र वह् धातुः अस्ति, वहति, वह् धातु, तस्मात् क्तप् प्रत्ययः विधीयते चेत् ऊढः इति रूपस्य सिद्धिः भवति। ऊढरतः, ऊढः रथः, येन सः ऊढरतः अनड्वान्, सः ऊढरतः वृषभः। अत्र वृषभस्य विषये उच्यते। वृषभेण रथः ऊढः अस्ति। वृषभेण रथः ऊढः अस्ति। रथः नियुक्तः अस्ति, मीन्स tied or fastened to the रथः and not left free इति अर्थः। स्पष्टं वा? भ्रमः अस्ति वा? आमां स्पष्टम्। अग्रे गच्छामः। उपहृतशुः रुद्रः। सर्वदा बहुव्रीहि समासस्य विग्रहवाक्य लेखनसमये तत्र विशेष्यं पदं किम् अस्ति इति ज्ञातव्यमेव। विशेष्यपदस्य अज्ञानेन विग्रहवाक्यस्य लेखनं बहु कष्टकरं। तर्हि अत्र रुद्रः इति स्पष्टम्। उपहृतपशुः रुद्रः, शिवः। उपहृत इत्यस्य पदस्य कः अर्थः? उपहरामि, उपहारः। उपहारः नाम आफ्, उपहरामि, गिफ्ट और दान or something. सम्यक्, उपहरामि इति अत्र लट्लकारस्य रूपम्। उपहृतः इति क्तप् प्रत्ययः। So pashuhu has been offered as gift unto somebody. एषः रुद्रः उपहृतः अस्ति।
Rudra gift has been given unto Rudra. Now what gift has been given? Pashuhu. Pashuhu upahrutah asti. The pashu has been given away as gift. Unto whom? Because atra dana kriya asti. Atah chaturthi vibhaktihi bhavatyeva. Yasmai. Ayam कीदृशः रुद्रः? उपहृतः पशुः यस्मै सः. एषः रुद्रः उपहाररूपेण पशुं प्राप्तवान् अस्ति. एषः रुद्रः उपहाररूपेण पशुं प्राप्तवान् अस्ति. अतः एषः रुद्रः उपहृतपशुः अस्ति. पुनश्च अस्मै रुद्राय पशुः उपहाररूपेण दत्तः अस्ति. दानव्यासित्यतः अत्र चतुर्थी विभक्तिः श्रूयते. महोदय, आदौ विशेषणं किम् इति द्रष्टव्यम्. इदानीं प्राप्तम् इति अस्ति, अतः तत्र द्वितीया विभक्ति प्रयोक्तव्यः. अतः यं सः इति विग्रहवाक्यं करणीयं वा सर्वदा? इदानीम् अत्र अस्मिन् प्रसङ्गे किन्तु क्रमः एवं भवति. विशेष्यमेव आदौ द्रष्टव्यं. नो चेत् इदानीं ग्रामः इति न दर्शयामि तर्हि प्राप्तोदकः इति पुल्लिङ्गपदं कः भवितुमर्हति? इत्यपि भवति. कश्चन जनः वा, कश्चन देशः वा, अथवा कश्चन यज्ञः वा, सूर्यः वा, किमपि न ज्ञायते. आमाम्. तस्य तत्र अस्माकं विवक्षा भवितुम् अर्हति किल. इदानीं ग्राम अपेक्षया अहं पथिकः इति स्वीकरोमि. पथिकः उदकं प्राप्तवान् इति अवगन्तुं शक्नुमः वा? तत्र तदर्थम् उदकप्राप्तः इति वक्तव्यम्. इदानीं वयं दृष्टवन्तः कूपपतितः. इदानीं कूपपतितः इत्यत्रापि कस्यचन जनस्य विषये प्रायः कश्चन जनः मार्गे गच्छति स्म, किन्तु सः कूपं न दृष्टवान्. कूपस्य ज्ञानं तस्य नासीत्. सः दूरवाणीयन्त्रं पश्यन् चलति स्म. हठात् सः कूपं पतति. कूपं पतति नाम तत्र द्वितीया विभक्तिः, किन्तु विवक्षितः अर्थः अस्ति कूपे पतितवान् इति. किन्तु अत्र सूत्रे उक्तं वर्तते पतितशब्दस्य प्रसङ्गे द्वितीया विभक्तिः एव प्रयोक्तव्या. अतः अहं सः कूपं पतितवान् इति उक्तवान्. इदानीम् अस्य कूपपतितः इत्यस्य विग्रहवाक्यं किं भवति? द्वितीया तत्पुरुषः समासः. कूपं पतितः किल. कूपं पतितः. यदि कूपपतितस्य शब्दः श्रूयते इति लिखामः चेत् कूपपतितस्य जनस्य शब्दः श्रूयते. सहायार्थं सः उच्चैः किमपि कथयति, आक्रोशं करोति, शब्दः श्रूयते. अधुना कूपपतितस्य इति शब्दस्य इति समस्तपदस्य विग्रहं कथं लिखामः? कूपं पतितः कामा तस्य. यतोहि षष्ठी विभक्तिः अत्र समस्तपदस्य दृश्यते. इदानीं भवती किं वदति? पथिकः गच्छति मार्गे, बहुकालानन्तरं सः जलं प्राप्नोति. अतः सः कीदृशः पथिकः? जलप्राप्तः पथिकः. प्राप्तोदकः तदेव किल. इदानीं तदेव प्राप्तोदकः नाम कर्ता भवति उदकं.
जलप्राप्तः पथिकः नाम कर्ता भवति पथिकः पथिकः जलं प्राप्नोति अत्र उदकं ग्रामं प्राप्नोति सूक्ष्मः भेदः जलं प्राप्तः पथिकः नाम जलं प्राप्तः इति द्वितीया तत्पुरुषः समासः जलं प्राप्तः पथिकः अत्र प्राप्तोदकः नाम कर्ता उदकं भवति उदकं ग्रामं प्राप्तवत् प्राप्नोत् इदानीं वयं कथायामपि कदाचित् पठामः ग्रामगतः ग्रामगतः सन्न्यासी भिक्षाटनं करोति अत्र अधुना कः समासः सर्वदा अस्माकं भ्रमः भवति ग्रामगतः इत्यत्र तत्पुरुषसमासः कर्तव्यः वा बहुव्रीहिसमासः कर्तव्यः वा इति तत्रापि कश्चन उपायः अस्ति यदि अन्तिमं पदं समस्तपदे यदि अन्तिमं पदं विशेषणम् अस्ति विशेषणम् इदानीं गतशब्दः विशेषणं वा आम् सर्वाणि क्तान्तानि सर्वाणि क्तान्तानि विशेषणानि विशेषणशब्दस्य लक्षणं किं भवति त्रिषु लिङ्गेषु अपि तस्य रूपाणि भवन्ति यथा गतः गता गतं गतम् किन्तु अत्र पश्यतु प्राप्तोदकः उदकशब्दस्य लिङ्गं किम् अस्ति उदकं नपुंसकलिङ्गं नपुंसकलिङ्गम् एव ऊढरथः रथशब्दस्य लिङ्गं किम् अस्ति रथः पुल्लिङ्गे अस्ति पुल्लिङ्गे एव भवति पशुः पुल्लिङ्गे एव भवति ओदनम् अथवा ओदनः इति लिङ्गद्वयं श्रूयते ओदनशब्दस्य पुल्लिङ्गरूपमपि अस्ति नपुंसकलिङ्गरूपमपि अस्ति किन्तु विशेषणं नास्ति एतत् अम्बरम् इति नपुंसकलिङ्गं पुरुषः इति पुल्लिङ्गशब्दः एव किन्तु तत्पुरुषसमासस्य प्रसङ्गे अन्तिमं शब्दं समस्तपदे यद् उत्तरपदं भवति समस्तपदे यद् उत्तरपदं भवति द सब्सिक्वेंट तत्तु विशेषणं भवति कश्चन उपायः भेदं तत्पुरुषसमासे तत्पुरुषसमासे ग्रामगतः इत्यत्र तत्पुरुषसमासः अस्ति ग्रामं गतः ग्रामगतः इतोपि एकं संशयम् उत्पादयामि वा आमाम् केवलं चर्चार्थम् इदानीं तत्पुरुषसमासे किम् उक्तम् उत्तरपदप्राधान्यम् इति उक्तम् इदानीम् उत्तरपदप्राधान्यम् इति कथनेन कः अभिप्रायः अस्तु अहं ग्राम इति पदं निष्कासयामि इदानीं वाक्यं पठतु गतः सन्न्यासी भिक्षाटनं करोति अत्र दोषः नास्ति किल व्याकरणदृष्ट्या कुत्रचित् गतः सन्न्यासी भिक्षाटनं करोति गतः इति पदं करोति इति क्रियापदेन सह अन्वयं प्राप्नोति वा सन्न्यासी करोति गतः करोति भिक्षाटनं करोति किन्तु यदि अहं द्वितीयं पदं निवारयामि ग्राम करोति अन्वयं प्राप्नोति वा क्रियापदेन सह ग्राम करोति नास्ति अर्थः एव नास्ति अर्थः एव नास्ति महोदय गतः करोति तत् अन्वयः अस्ति वा तत्र गतः करोति अत्र प्रथमा विभक्त्यन्तं पदं करोति करोति अपि किं प्रथमपुरुषः एकवचनं सन्न्यासी करोति गतः सन्न्यासी करोति कुत्र गतः इति तत्र अस्माकम् आकाङ्क्षा भवति तत्र इतोपि एकः प्रश्नः
अवशिष्यते कुत्र गतः इति तदा उत्तरं वक्तव्यं भवति। किन्तु यदि अहं गतः इति पदं निवारयामि केवलं ग्राम इति किं ग्राम इति तिष्ठति चेत् तर्हि ग्राम करोति इत्यत्र अन्वयः नास्ति। अतः अत्र उत्तरपदप्राधान्यं। किन्तु अत्र प्राप्तोदकः करोति अथवा प्राप्तोदकः अस्ति इत्येव वदामः। अत्र किम् अस्ति? उदकपदस्य लिङ्गं तु नपुंसकलिङ्गम्। उदकं किं करोति? उदकं किमपि न करोति। पुनश्च प्राप्तोदकः इत्यनेन ग्रामः अस्ति। ग्रामः इति पदस्य विशेषणम् अस्ति प्राप्तोदकः। यथा इदानीम् अहं लिखामि अत्र वीरपुरुषः रामः सीतायाः पतिः अस्ति। इदानीं पतिः अस्ति इति अन्वयः दृश्यते। रामः अस्ति इति अन्वयः दृश्यते। वीरपुरुषः अस्ति इत्यपि अन्वयः दृश्यते। किन्तु यदि केवलं वीरपुरुषः अस्ति, वीरपुरुषः सीतायाः पतिः अस्ति, तर्हि कः एषः वीरपुरुषः? रावणः अपि वीरपुरुषः एव। किन्तु अर्थः अस्पष्टः भवति। विशेषणम् अस्ति, रामः इति पदस्य विशेषणम् अस्ति। अतः वीरपुरुषः रामः डिपेंडेन्सी अस्ति। यदि वीरपुरुषः रामः इति वदामः एव वाक्यस्य बोधः भवति, नो चेत् भ्रमः एव जन्यते तत्र। एवमेव प्राप्तोदकः इति विशेषणं पदमस्ति, रामः इति विशेष्यं पदमस्ति। एतावत् परीक्षार्थं ज्ञातव्यम् इति नास्ति, किन्तु चर्चायाम् अयं विषयः उद्भूतः इति अस्माभिः विश्लेषणं किञ्चित् कृतम्। धन्यवादः महोदय। सर्वदा बहुव्रीहि समासे एतदेव भ्रमः सर्वदा भवति। अतः मम कृते तु तत्पुरुषे पुनः तत्र कर्मधारयः किमर्थं न? ग्रामः च असौ गतः इति किमर्थं न? किमर्थं ग्रामं गतः? तत्रापि भ्रमः भवति। तदा बहुधा तत्र अभ्यासं कृत्वा एव वयं स्पष्टं ज्ञातुं शक्नुमः तत्र किं विग्रहवाक्यं समीचीनं भवति इति। महोदय अन्तिमम् केवलं सन्देहम् इच्छामि वा? आमाम् अवश्यम्। इदानीं प्राप्तोदकः ग्रामः बहुव्रीहि भवति। प्राप्तोदकम् इति अस्ति चेत् तत् तत्पुरुषः भवति वा? नैव नैव, उदकम् अस्ति चेदपि उदकविशेषणं नास्ति। उदकम् इति विशेषणम् अस्ति। उदकं विशेषणं पदं नास्ति। न श्रूयते वा? हरि ओम्। हरि ओम्। अस्तु, अहम् इंटरनेट् परिवर्तनं करोमि, क्षम्यताम्। I will change the internet. हरि ओम्, अधुना श्रूयते वा? आमां श्रूयते।
महोदय पूर्वमेव सम्यक् आसीत् वा इति तत्पुरुषसमासस्य सम्यक् क्षम्यतां न श्रूयते महोदय। पुनः क्लेशः अभवत् अधुना स्पष्टम् अस्ति वा इदानीं स्पष्टम्। पुनः वदामि उदकम् इति पदं नपुंसकलिङ्गात्मकम् अस्ति इतोपि एकं पदं लिखामि अत्र इदानीम् उष्णोदकम् उष्णोदकम् आनय अत्र कः समासः तत्पुरुष तत्पुरुषे कः भेदः कर्मधारयः कर्मधारय विग्रहवाक्यं किं भवति उष्णं जलं उदकं नाम जलमेव उदकं उष्णं च तत् उदकम् अत्र कर्मधारयः अतः तत्र प्रसङ्गानुरोधेन एव निर्णयः कर्तव्यः अभ्यासेन सारल्यं भवति इतोपि भ्रमोत्पादकानि पदानि बहूनि सन्ति अग्रे गच्छामः इदानीम् उद्धृत ओदना उद्धृतौदना उद्धृत ओदना स्थाली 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 नाम प्लेट स्थालिका ದೊಡ್ಡ ಬಿಂದಿಗೆ ಇದೆ ದೊಡ್ಡ ಬಿಂದಿಗೆ ಇದೆ ಆ ಬಿಂದಿಗೆಯಲ್ಲಿ ಸಂಪೂರ್ಣವಾಗಿ ತುಂಬಿದೆ ಒಂದು ತಟ್ಟೆ ಯೂಸ್ ಮಾಡಿ ಆ ಬಿಂದಿಗೆನಿಂದ ಅನ್ನದು ಉದ್ಧರಣ ಮಾಡ್ತಿದೀವಿ ಸೊ ವಿ ಆರ್ ಸಪರೇಟಿಂಗ್ ದಿ ಓದನಂ ಫ್ರಮ್ ದಿ ಪಾತ್ರಂ ಓಕೆ ಸೊ ಅತ್ರ ಪಂಚಮಿ ವಿಭಕ್ತಿ or when we take the odanam in the sthali we may put it in the plate ಸ್ಥಾಲಿಯಲ್ಲಿ ಓದನ ತಗೊಂಡು ತಟ್ಟೆಯಲ್ಲಿ ಬಡಿಸ್ತೀವಿ ಹಿಂಗೆ ಉದ್ಧೃತಂ ಓದನಂ ಯಸ್ಯಾಹ ಸ್ಥಾಲಿ ಇತಿ ಪದಾರ್ಥಸ್ಯ ವಿಶೇಷಣಂ ಉದ್ಧೃತ ಓದನ ಅತ್ರ ಪಂಚಮಿ ವಿಭಕ್ತಿ because there is some separation of odanam from the sthali श्रूयते वा सम्यक् न श्रूयते महोदय किञ्चित् मध्ये मध्ये न श्रूयते एव अस्तु तर्हि पुनः स्थानपरिवर्तनं कर्तव्यम् इंटरनेट परिवर्तनं कृतम् अधुना स्थानपरिवर्तनं एवमेव समस्या कदाचित् सम्यक् भवति कदाचित् सम्यक् न भवति अस्तु उपरि गच्छामि द्वितीये अट्टे उपविशामि चेत् तत्र कदाचित् सम्पर्कः इतोपि बलवान् भवति नो चेत् मोबैल् डेटा करोमि आनयामि अधः स्थापितं झटिति आनयामि ಅನುಮಾನದ ಪ್ರಶ್ನೆಗಳು ಸ್ವಲ್ಪ ಕಡಿಮೆ ಕೇಳಿ ಯಾಕೆಂದ್ರೆ ಬೇಗ ಮುಗಿಸೋಣ ಓದ್ಕೊಳ್ಳೋದು ತುಂಬಾ ಇದೆ ದಯವಿಟ್ಟು ಎಲ್ಲರೂ ಅಷ್ಟು ಮಹೋದಯ ದಯವಿಟ್ಟು ಯಾಕೆಂದ್ರೆ ಮುಗಿಸಿ ಓದೋದು ತುಂಬಾ ಇದೆಯಲ್ಲ ಅಕ್ಕ ಯಾವಾಗ್ಲೂ ಇದೇ ಕನ್ಫ್ಯೂಷನ್ ಆಗ್ತಿತ್ತು ಮಹೋದಯ ಅದ್ ಏನದು ತತ್ಪುರುಷನ ಬಹುವ್ರೀಹಿನ ಗೊತ್ತೇ ಆಗ್ತಿರ್ಲಿಲ್ಲ ಅದಕ್ಕೆ ಕೇಳಿದೆ ಇಲ್ಲ ಎಕ್ಸಾಮ್ ಆದ್ಮೇಲೆ ನಿಮ್ ಡೌಟ್ಸ್ ಎಲ್ಲ ಕ್ಲಾರಿಫೈ ಮಾಡ್ತೀನಿ ನಾನು
ಇಂಟರ್ನೆಟ್ ಒನ್ಸ್ ಮೋರ್. ಹಂಗಪ್ಪ ಬರೆಯೋದು ಇದನ್ನ ಹೆಂಗ್ ಗೊತ್ತಾಗತ್ತೆ ಬಹುವ್ರೀಹಿನ ಇದ ಅಂತ ನಮ್ಗೆ ಅಲ್ವಾ? ಅದೇ ಅದು ಯಾವ್ದಿಲ್ಲ ಅಂದ್ರೆ ತತ್ಪುರುಷ. महोदय महोदय मारुतिराम महोदय अस्माकं कृते तर्जयन् अस्ति, डौट्स् मा पृच्छतु इति। ಓದ್ಕೊಳ್ಳೋದು ತುಂಬಾ ಇದೆ ಮಹೋದಯ, ಅದಕ್ಕೋಸ್ಕರ ಅಷ್ಟೇ ಹೇಳಿದೆ. ನಾನೇನು ಐ ಆಮ್ ನಾಟ್ ಕಂಪ್ಲೈನಿಂಗ್. ನಮಸ್ಕಾರ. ಈಗ ಸ್ಪಷ್ಟವಾಗಿ ಕೇಳಿಸುತ್ತಾ? ಆಫ್ ಮಾಡ್ಬಿಟ್ಟು ಹೋಗ್ತೀನಿ, ನನ್ಗೇನ್ ತೊಂದರೆ. ಈಗ ಸ್ಪಷ್ಟವಾಗಿ ಕೇಳಿಸುತ್ತಾ? आमां ಡಿಸ್ಟರ್ಬೆನ್ಸ್ ಇಲ್ಲ ಅಂದ್ರೆ ಬ್ರೇಕ್ ಆದ್ರೆ ದಯವಿಟ್ಟು ಹೇಳಿ. ಕಂಟಿನ್ಯೂ. ಸೊ ಈ ಅತ್ರ ಪಂಚಮಿ ವಿಭಕ್ತಿ ಅಸ್ತಿ ಯಸ್ಯಾಹ ಸ್ಥಾಲೀತಃ ಓದನಂ ಉದ್ಧೃತಂ ವರ್ತತೆ. ಸಪರೇಷನ್ ಆಫ್ ಓದನಂ ಫ್ರಮ್ ಸ್ಥಾಲಿ, ಅತಃ ಅತ್ರ ಪಂಚಮಿ ವಿಭಕ್ತಿ. ಪೀತಂ ಅಂಬರಂ ಏತತ್ತು ಪ್ರಸಿದ್ಧಂ ಸರ್ವೇ ಜಾನಂತಿ ಅಪಿ. ಪೀತಂ ಅಂಬರಂ ಯಸ್ಯ ಸಹ ಸಹ ಪೀತಂ ಅಂಬರಂ ಧರತಿ. ಪೀತಂ ಅಂಬರಂ ಅಸ್ಯ ಹರೇಃ ಭವತಿ. ಪೀತಂ ಅಂಬರಂ ಯಸ್ಯ ಸಹ ಹರಿಃ. वीरपुरुषः ग्रामः. इदानीं सम्यक् पश्यन्तु. वीरपुरुषः रामः इति अत्र लिखितं, किन्तु अत्र वीरपुरुषः ग्रामः. तर्हि अयं ग्रामः कीदृशः? यत्र वीरपुरुषाः निवसन्ति तादृशः ग्रामः. वीराः पुरुषाः यस्मिन् सः वीरपुरुषः ग्रामः इत्यत्रापि बहुव्रीहिः. अत्र सप्तमी, अत्र द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी इति क्रमेण उदाहरणानि लिखितानि सन्ति. अग्रिमं सूत्रं पश्यामः. क्षम्यतां किम् सप्तमी विशेषणे बहुव्रीहौ. सप्तम्यन्तं विशेषणं च बहुव्रीहौ पूर्वं प्रयोज्यं स्यात्. अत्र सप्तम्यन्तम् इति एकः अंशः, विशेषणम् इति द्वितीयः अंशः. अत्र सप्तम्यन्तं कण्ठे कालः, अत्र विभक्तिलोपः अपि नास्ति. कण्ठे कालः. नियमः किम् अस्ति? यदि समस्तपदम् उच्यते तदा प्रातिपदिकानां मेलनं भवति, विभक्तिः तु अन्ते योज्यते. किन्तु अत्र प्रातिपदिकस्यापि विभक्तिलोपः नास्ति. एतादृशाः शब्दाः अपि सन्ति. कण्ठे कालः, कालः कण्ठे यस्य सः इति सप्तम्यन्तं. सप्तम्यन्तं पदम् अत्र अस्ति. पुनश्च विशेषणरूपेण चन्द्रशेखरः, चन्द्रः शेखरे यस्य सः. चक्रपाणि, चक्रं पाणौ यस्य सः. एतत्तु व्यधिकरण बहुव्रीहिः. अत्र दृश्यते वा? कालः इति प्रथमा, कण्ठे इति सप्तमी, चन्द्रः इति प्रथमा, शेखरे इति सप्तमी, चक्रम् इति प्रथमा, पाणौ इति सप्तमी. व्यधिकरण बहुव्रीहिः. अत्र प्राप्तम् उदकं प्रथमा प्रथमा, ऊढः रथः प्रथमं प्रथमा प्रथमा, उपहृतः पशुः प्रथमा प्रथमा, उद्धृतम् ओदनं, पीतम् अंबरं, वीराः पुरुषाः. समानाधिकरणः बहुव्रीहिः. विग्रहवाक्ये पदानां विभक्तिः समाना वर्तते, किन्तु अत्र विग्रहवाक्ये पदानां विभक्तिः भिन्ना वर्तते. एकत्र प्रथमा एकत्र सप्तमी, एकत्र प्रथमा एकत्र सप्तमी, एकत्र प्रथमा एकत्र सप्तमी इति व्यधिकरण बहुव्रीहि. तदर्थमेव भिन्नं सूत्रं पठितं वर्तते अष्टाध्याये. इदानीम् अपरं सूत्रं पश्यामः. धिङ्नां
धिङ् नामान्यन्तराले, धिङ् नामान्यन्तराले, दिशः दिक् नाम अत्र दिशः, दिक् दिशौ दिशः, प्रथमा विभक्तिः बहुवचनं डायरेक्शन्स्, अन्तरालार्थे अन्यपदार्थे गम्यः ययोः अन्तरालः तादृशौ दिग्वाचकसुबन्तौ समस्येते सः बहुव्रीहिः। वृत्तिवाक्यं किञ्चित् क्लिष्टकरम् अस्ति, अतः उदाहरणं दृष्ट्वा एव अवगन्तुं प्रयत्नं कुर्मः। दक्षिणपूर्वा, दक्षिणस्याः पूर्वस्याः च दिशः यत् ಅಂತರಾಲಂ, ಅಂತರಾಲಂ ಅಂದ್ರೆ ಬಿಟ್ವೀನ್. ಇದು ದಕ್ಷಿಣ ಅಂದ್ರೆ ಏನು? ಸೌತ್. ಪೂರ್ವ ಅಂದ್ರೆ ಸ್ಪಷ್ಟವಾಗಿ ಕೇಳಿಸ್ತಿದ್ಯಾ? ಈಸ್ಟ್. ಇಂಟರ್ನೆಟ್ ಸಮಸ್ಯೆ ಇಲ್ಲ ತಾನೆ? ಇಲ್ಲ ಇಲ್ಲ. ಈಸ್ಟ್. ಈಗ ಈಸ್ಟ್ಗೂ ಸೌತ್ಗೂ ಮಧ್ಯ ಇರೋ ದಿಕ್ಕು ನಾವು ಆಂಗ್ಲದಲ್ಲಿ ಏನ್ ಹೇಳ್ತೀವಿ? ಸೌತ್ ಈಸ್ಟ್. ಸೌತ್ ಈಸ್ಟ್ ಅಂತ ಹೇಳ್ತೀವಿ. ಈ ಸೌತ್ ಈಸ್ಟೇ ದಕ್ಷಿಣ ಪೂರ್ವ ಅಂತ ಬಹುವ್ರೀಹಿ ಸಮಾಸ ಘಟಿತಂ ಪದಂ. ದಕ್ಷಿಣಸ್ಯಾಹ ಪೂರ್ವಸ್ಯಾಹ ಚ ದಿಶಃ ಯದ್ ಅಂತರಾಲಂ, ದ ಡೈರೆಕ್ಷನ್ ವಿಚ್ ಇಸ್ ಇನ್ ಬಿಟ್ವೀನ್ ಸೌತ್ ಅಂಡ್ ಈಸ್ಟ್, ಸಾ ದಿಕ್. ದಿಕ್ ಇತಿ ಅತ್ರ ವಿಶೇಷ್ಯಂ ಪದಂ. ದಕ್ಷಿಣ ಪೂರ್ವ ದಿಕ್, ಸೌತ್ ಈಸ್ಟ್ ದಿಕ್. ಉತ್ತರ ಪೂರ್ವ ದಿಕ್, ನಾರ್ತ್ ಈಸ್ಟ್. ಉತ್ತರಸ್ಯಾಹ ಷಷ್ಠಿ, ಪೂರ್ವಸ್ಯಾಹ ಷಷ್ಠಿ, ದಿಶಃ ಯದ್ ಅಂತರಾಲಂ. ದಿಶಃ ನಾಮ ಅತ್ರ ಪ್ರಥಮ ವಿಭಕ್ತಿ ಬಹುವಚನಂ 1.3 ಯದ್ ಅಂತರಂ, ನಾರ್ತ್ ಈಸ್ಟ್ ದಿಕ್ ಇತಿ ಅತ್ರ ಅರ್ಥಃ. ಸೌತ್ ಈಸ್ಟ್ ನಾರ್ತ್ ಈಸ್ಟ್. ಈ ಸೌತ್ ಈಸ್ಟ್ ನಾರ್ತ್ ಈಸ್ಟ್ ಯಾವ ಪದ ಪ್ರಯೋಗ ಮಾಡ್ತೀವೋ ಅದು ಬಹುವ್ರೀಹಿ ಸಮಾಸ ಅಂತ ನಾವು ಮನಸ್ಸಲ್ಲಿ ಇಟ್ಕೋಬೇಕು. ಕೇನ ಸೂತ್ರೇಣ ಏತಾದೃಶಂ ಪದಂ ಸಿದ್ಧ್ಯತಿ? ದಿಕ್ ನಾಮಾನಿ ಅಂತರಾಲೆ, ದಿಕ್ ನಾಮಾನಿ ಅಂತರಾಲೆ, ದಿಕ್ ನಾಮಾನಿ ಡೈರೆಕ್ಷನ್ ವರ್ಡ್ಸ್, ಅಂತರಾಲೆ ಇನ್ ಬಿಟ್ವೀನ್, ದಿಶಃ ಡೈರೆಕ್ಷನ್ಸ್, ಅಂತರಾಲಾರ್ತೆ ಇನ್ ಬಿಟ್ವೀನ್, ಅನ್ಯ ಪದಾರ್ಥೆ ಗಮ್ಯಃ. So though we are using south and east, we are neither referring to south nor east. Atah anya padartha pradhanyam vartate. South east we are referring to. We are not referring to south nor we are referring to east. Yayoho, yayoho dik, yayoho antaralah, the in between which two, tadrushau dikvachaka subantau. So dakshinasyaah purvasyaah samasyete saha bahuvrihi. That is what this vritti vakyam is telling. So there has to be two subantau, two words which indicate two different directions. By those two directions, south and east, we are neither referring to south nor referring to east. We are referring to what is in between south and east. That is this anya pada pradhanyam, that is southeast. Southeast. Southeast, northeast, southwest, northwest. Tatra sarvatra anena sutrena samasah क्रियते. बहुव्रीहिः इति समासस्य नाम. तृतीयम् अस्ति अत्र तेन सह इति तुल्ययोगे. तुल्ययोगे वर्तमानं यत् सह इति पदं तत् तृतीयान्तेन सह समस्यते. सह बहुव्रीहिः. सपुत्रः अथवा सह पुत्रः, पुत्रेण सह वर्तते इति अर्थः. सामात् स अमात्यः, स अमात्यः, अमात्यः नाम मंत्री, अथवा सह अमात्यः, सहामात्यः, अमात्यैः सह वर्तते. अत्र एकवचनमपि शक्यते अमात्येन सह. यदि तत्र विवक्षा बहुवचने अस्ति तर्हि अमात्यैः, यदि अत्र विवक्षा बहुवचने अस्ति तर्हि पुत्रैः सह वर्तते इति सपुत्रः इत्यपि शक्यते. इदानीं सपुत्रः दशरथः, सपुत्रः दशरथः, सपुत्रः दशरथः उत्सवम् आचरति. तर्हि अत्र प्रायः तस्य त्रयः अपि पुत्राः आसन्. सः एकाकी
उत्सवस्य आचरणं न करोति, सपुत्रः एव सः उत्सवस्य आचरणं करोति। अस्मिन् प्रसंगे सपुत्रः इति दशरथस्य विशेषणम् अस्ति, तर्हि पुत्रैः सह वर्तते इति सपुत्रः। अत्रापि प्रथमा विभक्तिः एतत्तु भिन्नमेव, क्षम्यताम्, पुत्रैः सह वर्तते इति वयं वक्तुं शक्नुमः। यदि एकः एव पुत्रः कृत्वा उत्सवम् आचरति चेत् तदा पुत्रेण सह वर्तते इति। अत्र स पुत्रः अपि शक्यते, सः पुत्रः इत्यपि शक्यते। महोदय, सपुत्राः इति साधु नास्ति किल? सपुत्राः इत्यपि भवतु, किन्तु इदानीं सपुत्राः इति अस्ति चेत् अत्र विशेष्यं पदं किम्? चिन्तयामः। सपुत्राः पाण्डवाः युद्धार्थं गच्छन्ति, तर्हि एकैकः अपि पाण्डवः स्वस्य पुत्रैः सह युद्धार्थं गच्छति। अत्र पाण्डवाः इति बहुवचने अस्ति, अतः 1.3, अतः अत्रापि 1.3 सपुत्राः पाण्डवाः। युधिष्ठिरः स्वस्य पुत्रैः सह, भीमः स्वस्य पुत्रैः सह, एवम् अयं प्रयोगः अपि साधुः एव, सपुत्राः पाण्डवाः। अतः विशेषस्य यद् लिङ्गं यद् वचनं भवति तदेव लिङ्गं वचनं विभक्तिः च विशेषणस्य। अतः सपुत्राः पाण्डवाः इति वक्तव्यम्। अत्र सपुत्रः दशरथः इत्यस्य अर्थः त्रयः पुत्रः अपि भवितुम् अर्हति किल, एकः इत्येव नास्ति। नास्ति तत्र, तर्हि कथायां कः प्रसङ्गः इति अस्माभिः द्रष्टव्यः। इदानीं यदि अश्वत्थामा तत्र पाण्डवसेनां प्रविश्य सः किं करोति, द्रौपद्याः पुत्रान् मारयति। तर्हि यदि सः पाण्डवान् अपि मारयति चेत् तर्हि वयं वक्तुं सपुत्राः, अथवा एवं वक्तुं शक्नुमः, क्षम्यतां, सपुत्राः कौरवाः युद्धे मारिताः। अस्य वाक्यस्य कः अभिप्रायः? कौरवाः तु अवश्यं मारिताः, किन्तु कौरववंशस्य अपि नाशः अभवत्। कथं? यतोहि कौरवस्य पुत्राः अपि मारिताः। अतः अग्रे कौरववंशस्य अभिवृद्धिः एव न भविष्यति, यतोहि कौरवाणां पुत्राः अपि मारिताः। सपुत्राः कौरवाः, पुत्रेण सह एते अपि मारिताः इति। पुत्राः अपि मारिताः, कौरवाः अपि मारिताः। दुर्योधनादयः, दुःशासनादयः ते मारिताः, तेषां पुत्राः अपि मारिताः। अस्तु, केवलं किम् अत्र केषाञ्चन छात्राणां जिज्ञासा अस्ति इति एकं ग्रन्थं दर्शयामि, तदनन्तरम् अभ्यासकार्यं कुर्मः। समासार्थं ग्रन्थद्वयं प्रसिद्धं वर्तते, समासकुसुमावलिः, समासचक्रं च। समासकुसुमावलिः गणे स्थापयामि। समासकुसुमावली कश्चन अतीव प्रसिद्धः ग्रन्थः। अत्र आङ्ग्लभाषया अपि अर्थाः लिखिताः सन्ति। एतं ग्रन्थं संविभजामि, अनन्तरं गणे भवन्तः पश्यन्तु। अपरः ग्रन्थः अस्ति समासचक्रम् इति। प्रायः अयं ग्रन्थः केवलं 18 पेजेस्, तथापि समासविषये प्रायः सर्वे अपि अंशाः अस्मिन् ग्रन्थे चर्चिताः सन्ति, समासचक्रम्। किन्तु अत्र किम् एवम् आङ्ग्लभाषार्थः नास्ति, किन्तु मन्दं पठामः चेत् वयम् अवश्यम् अवगच्छामः, क्लेशः न भवति। किमर्थं न दृश्यते? लोडिङ्ग् भवति। इदानीम् उदाहरणार्थं केवलं वाक्यद्वयं। श्रीगणेशाय नमः। अस्तु, मङ्गलवाचकम्। षोडा समासाः संक्षेपात् 28 पुनः।
संक्षेपतः वक्तव्यं चेत् समासः 6 टाइप्स षोडा। यदि विस्तरेण वक्तव्यं चेत् अष्टाविंशतिधा 28 टाइप्स। तर्हि हाउ आर द डिफरेंट टाइप्स? नित्य अनित्यत्व योगेन नित्य समासः अनित्य समासः, लुक् समासः अलुक् समासः, एवं समासः द्विधा। एवं मत तत्र अष्टधा तत्पुरुषः सप्तधा कर्मधारयः। 7 टाइप्स ऑफ तत्पुरुषः प्रथमा द्वितीया तृतीया विभक्तिमाश्रित्य पुनः कर्मधारयः। सप्तधा च बहुव्रीहिः, इवन बहुव्रीहि इज ऑफ 7 टाइप्स। द्विगुः आभाषितः द्विधा, द्वन्द्वः अपि द्विविधः ज्ञेयः। द्वन्द्व समासः इतरेतर द्वन्द्वः समाहार द्वन्द्वः, अव्ययी भावः द्विधा मतः। तेषां पुनः समासानां प्राधान्यं स्यात् चतुर्विधम्। पूर्वपद प्राधान्यम्, उत्तरपद प्राधान्यम्, द्वयोः पदयोः प्राधान्यम्, अन्यपद प्राधान्यम्, एवं चतुर्विधम्। एवमत्र प्रथमवारं पठने कश्चन क्लेशः स्यात्, किन्तु अनन्तरम् इदानीं ग्रामं गतः ग्रामगतः, कृष्णं श्रितः कृष्णश्रितः, द्वितीया तत्पुरुषः यथा उदाहरणानि, कृष्णं श्रितः ग्रामं गतः कान्तारम् अतीतः। तृतीया तत्पुरुषः यथा शङ्कुलया खण्डः शङ्कुलाखण्डः, धान्येनार्तः धान्यार्तः, मासेन पूर्वः मासपूर्वः। एते एव अत्र एतानि एव उदाहरणानि अस्माकं पाठ्यक्रमे अपि निवेशितानि। यतोहि समासचक्रम् इति कश्चन प्रसिद्धः समासबोधकः ग्रन्थः, ग्रन्थद्वयम् अपि स्थापयामि, किन्तु अत्र आङ्ग्लभाषया अपि अर्थाः उक्ताः इत्यतः प्रयोजनं भवति, अधिकं प्रयोजनं भवति। अस्य ग्रन्थस्य कायः अपि अधिकः नास्ति, 30 पेजेस् एव, अतः सरलतया वयं पठितुं शक्नुमः। तत्र टीका अस्ति, सम्मरी अस्ति, एग्जाम्पल्स्, पुनः तत्र आङ्ग्लभाषया अपि अर्थाः लिखिताः सन्ति। ग्रन्थद्वयम् अपि अहं गृहे स्थापयामि। तर्हि अधुना अभ्यासभागं पश्यामः। अन्यपदार्थप्राधान्यं कस्मिन् समासे प्रायः भवति? बहुव्रीहि। बहुव्रीहि समासे समस्तं पदं किं भवति? विशेषणं भवति। बहुव्रीहि समासे समस्तपदस्य लिङ्गं कस्य अनुगुणं भवति? विशेष्यस्य अनुगुणं। तदेव अन्यपदस्य विशेष्यस्य इति लेखनीयम्। अन्यपदस्य विशेष्यस्य। विशेषणस्य लिङ्गं कथं निर्धार्यते सामान्यतः? विशेष्यस्य लिङ्गम् अनुसृत्य इत्येव लिङ्गम्। We'll have to write that shloka, right, Mahodaya? यल्लिङ्गं यद्वचनम्। अत्र एकवाक्येन उत्तरम् अस्ति, अतः श्लोकः लिख्यते चेत् वरमेव। यत् तद् शब्दप्रयोगः कस्मिन् समासे भवति? बहुव्रीहि। बहुव्रीहि समासे भवति। सूत्राणि व्याख्यात अनेकम् अन्यपदार्थे। अत्र उदाहरणद्वयं वा स्मरन्तु। पीताम्बरं सुलभम् अस्ति, षष्टि। वीरपुरुषः अपि सुलभम् अस्ति, वीरपुरुषः ग्रामः, सप्तमी। अतः उदाहरणद्वयं वा लिखन्तु। पीताम्बरः हरिः, वीरपुरुषः ग्रामः। दिङ् नामानि अन्तराले, सौत् ईस्ट् इति स्मरन्तु। दिक् दक्षिण पूर्व, दक्षिणपूर्व तदस्ति किल, दक्षिणपूर्व। नार्त् ईस्ट् उत्तर, सो SENE इति क्लू। दक्षिणपूर्व उत्तरपूर्व। विग्रहवाक्यं दक्षिणायाः च पूर्वायाः च दिशः यद् अन्तरालम्, दिशः यद् अन्तरालम् इति स्मर्तव्यं विग्रहवाक्यं। सप्तमी विशेषेण बहुव्रीहौ, अत्र व्यधिकरणः। अत्र कण्ठे कालः इति विभक्तिलोपः नास्ति, चक्रपाणिः इत्यत्र विभक्तिलोपः अस्ति, किन्तु विग्रहवाक्ये सप्तम्यन्तं पदमस्ति पाणौ। पाणौ नाम पाणिशब्दस्य सप्तमी विभक्तिः एकवचनं। पाणिः पाणौ, हरिः हरौ।
चक्रपाणिः। विग्रहवाक्यं विलिख्य समासनाम लिखत। अत्र सर्वेषां समासनाम तु बहुव्रीहिः एव। तर्हि कण्ठे कालः विग्रहवाक्यं व्यधिकरण बहुव्रीहि। व्यधिकरण कालः बहुव्रीहिः। कण्ठी यस्य सः। सम्यक्। उद्धृतौदना उद्धृतम् ओदनं यस्याः सा। पंचमी। पीताम्बरः पीतम् अम्बरं यस्य सः षष्ठी। षष्ठी इति न लेखनीयं, केवलं स्मर्तव्यं। नाम तु बहुव्रीहिः इत्येव भवतु। उत्तरपूर्व दिशौ यदा उत्तरस्याः पूर्वस्याः च दिशो अन्तरालम्। यदन्तरालम्। दिशो यद् अन्तरालम्, यदन्तरालम् इति लिखन्तु। यद् अन्तरालम्। यत् तत् शब्दं भवेदेव वा? तदेव किल, यत्तत् शब्दयोगः कस्मिन् समासे भवति? बहुव्रीहौ भवति। यदन्तरालं सा किं दक्षिणपूर्वादिक् इति, सा उत्तरपूर्वादिक् इति किमपि यत्तत् इति भवत्येव। सामात्यः अमात्यैः सह वर्तते इति। चन्द्रशेखरः चन्द्रः शिखरे यस्य सः। शेखर इति पदस्य कः अर्थः? नीलकण्ठः ईश्वरः एव, किन्तु शेखरपदस्य कः अर्थः? चन्द्रः कुत्र वर्तते? शिखरे। ಶಿಖರ ಇಂದ ಬಂದಿದೆ ಶೇಖರ. शेखर शिखा शिखास्तमाल्यं। शिखास्तमाल्यं, माल्यं नाम माला। यद् माल्यं शिखास्तं वर्तते तत् शिखास्तम्। ಅಲ್ಲಿ ಚಂದ್ರ ಕೂತಿದ್ದಾನೆ ಅಂತ. ಓಕೆ. ಸೊ ಶೇಖರ ಅಂದ್ರೆ ಗಾರ್ಲೆಂಡ್ ದಟ್ ಇಸ್ ವೋರ್ನ್ ಆನ್ ದ ಹೆಡ್. ಚಂದ್ರಶೇಖರ ಅಂದ್ರೆ ಅದರ ಮೇಲೆ ಚಂದ್ರ ಕೂತಿದ್ದಾನೆ. ಕನ್ನಡದಲ್ಲಿ ನೋಡೋಣ, ನಮ್ಗೆ ಸ್ಪಷ್ಟವಾಗಬಹುದು. ತಲೆಗೆ ಮುಡಿಸಿರುವ ಪುಷ್ಪದ ಸರ ಶೇಖರ. ಶಿಖೆಯ ಮೇಲೆ ಮುಡಿಸಿರುವ ಹೂವಿನ ಮಾಲೆ. ಸೊ ಚಂದ್ರಶೇಖರ ಮೀನ್ಸ್ ಆನ್ ಟಾಪ್ ಆಫ್ ದಟ್ ಶೇಖರ ದೇರ್ ಇಸ್ ಚಂದ್ರ ಫಾರ್ ಶಿವ. Therefore is called Chandrasekhara. Or another word is ಶೇಖರ ಅಂದ್ರೆ ಶಿಖರ ಶೇಖರ ಆತರ ಅನ್ಕೊಂಡಿದ್ವಿ. ಮೋಸ್ಟ್ಲಿ ಪರ್ವತ ಆತರ ಏನೋ ಇರ್ಬೇಕು ಅಂತ. ಇಲ್ಲ ಇಲ್ಲ, ನಾನು ಇನ್ನ ನೆಕ್ಸ್ಟ್ ಲೆವೆಲ್. ಶಿಖೇನ ಬೆಟ್ಟದ ತರ ತಲೆ ಮೇಲೆ ಕಟ್ಕೊಂಡಿರ್ತಾನಲ್ಲ, ಅದಕ್ಕೆ ಶೇಖರ ಅನ್ಕೊಂಡೆ. ಶೇಖರ ಆ ಅರ್ಥಗಳು ಇದೆ, ಆ ಅರ್ಥಗಳು ಇಲ್ಲ ಅಂತಿಲ್ಲ. ಯಾಕೆಂದ್ರೆ ಶೇಖರ ಅನ್ನೋದಕ್ಕೆ ಶೃಂಗ ಶಿಖರ ಅದು ಇದೆ. ಶೇಖರ ಅನ್ನೋದಕ್ಕೆ ಮುಕುಟ ಕಿರೀಟ. ಬಟ್ ಮುಕುಟ ಕಿರೀಟ ಶಿವ ಹಾಕಲ್ಲ. ಶೇಖರ ಲವಂಗ ಇದೆ, ಅದು ಲವಂಗನು ಇಲ್ಲಿ ಆಗಲ್ಲ. ನುಗ್ಗೆ ಬೇರುನು ಆಗಲ್ಲ. ಹಾಗಾದ್ರೆ ಎರಡು ಅರ್ಥಗಳು. ಶಿರೋಭೂಷಣ. ಇವಾಗ ಈ ಅರ್ಥ ತಗೊಂಡ್ರೆ ಚಂದ್ರಶೇಖರ ಶಿರೋಭೂಷಣ, ಆವಾಗ ನಾವು ಯಾವ ಸಮಾಸ ಬಹುವ್ರೀಹಿ ಸಮಾಸನೇ. ಬಟ್ ಹೆಂಗ್ ಮಾಡ್ತೀವಿ? ಪೀತಾಂಬರ ತರ. ಪೀತಂ ಅಂಬರಂ ಯಸ್ಯ ಸಹ, ಚಂದ್ರಃ ಶೇಖರಃ ಯಸ್ಯ ಸಹ. ಚಂದ್ರನೇ ಶಿರೋಭೂಷಣ, ಯಸ್ಯ ಸಹ ಅಂತ ಬರುತ್ತೆ. ಬಟ್ ಈ ಒಂದು ಅರ್ಥ ತಗೊಂಡ್ರೆ ಅಂದ್ರೆ ಇದೊಂದು ಭೂಷಣ ಇದೆ, ಅದ್ರ ಮೇಲೆ ಚಂದ್ರ ಕೂತಿದ್ದಾನೆ. ಆವಾಗ ಚಂದ್ರ ಶೇಖರೇ ಯಸ್ಯ ಸಹ, ಸಪ್ತಮಿ ಬರ್ಬೇಕು ಅವಾಗ. ನಾವು ಶಿವನ ಸ್ವಲ್ಪ ಕ್ಲೋಸ್ ಅಪ್ ಅಲ್ಲಿ ನೋಡ್ಬೇಕು. ಅದೇ ಭೂಷಣದ ಮೇಲೆ ಭೂಷಣನ ಚಂದ್ರ ಅಂತ. ಆವಾಗ ಸಪ್ತಮಿನ ಷಷ್ಠಿನ
ವಿಗ್ರಹ ವಾಕ್ಯದಲ್ಲಿ ಅಂತ ನಮ್ಗೆ ಸ್ಪಷ್ಟತೆ ಬರುತ್ತೆ. ನಿನ್ನೆ ಶಿವರಾತ್ರಿಲಿ ಯಾರು ನೋಡ್ಲಿಲ್ವಾ? ಅಸ್ತು ಸಮಸ್ತಂ ಪದಂ ಲಿಖತ ಪ್ರಾಪ್ತಂ ಉದಕಂ ಯಂ ಸಹ ಪ್ರಾಪ್ತೋದಕಃ. अत्र सः अस्ति अतः प्राप्तोदकः इति समस्तं पदं पुल्लिङ्गे भवतु. ऊढः रथः येन सह ऊढरथः. त्रीणि नेत्राणि यस्य सः त्रिनेत्र ತ್ರಿನೇತ್ರಃ. ತ್ರಿನೇತ್ರಃ. ಹೆಂಗಪ್ಪ ತ್ರಿನೇತ್ರಂ ತ್ರಿನೇತ್ರಾನ್ ಅಂದ್ರೆ ಇಲ್ಲಿ ಸಹ ಅಂತಿದೆ. ಸೊ ಇದರಿಂದಾನೇ ನಮ್ಗೆ ಸ್ಪಷ್ಟ ಆಗ್ಬೇಕು. ತ್ರಿನೇತ್ರಃ ಅಂತ ಇದನ್ನು ಪುಲ್ಲಿಂಗದಲ್ಲೇ ಬರ್ಲಿ. ಜಿತಾನಿ ಇಂದ್ರಿಯಾಣಿ जितेन्द्रिय ಜಿತೇಂದ್ರಿಯ. ಯಾ ಅಂತ ಬರ್ಬೇಕು. ಮೃಗಸ್ಯ ನಯನೆ ಇವ ನಯನೆ ಯಸ್ಯಾಹ ಸಾ ಮೃಗನಯನ ಅದನ್ನ ನಯನಿ, ಅದು ನಯನಿ ಅಲ್ವಾ? ಮೃಗನಯನಿ ಇರ್ಬೇಕು. ಮೃಗನಯನಿ ಆಕ್ಚುಲಿ, ಬಟ್ ಮೃಗನಯನಿ ನಯನಿ ಅಂತ ಇದ್ದಿದ್ರೆ ನಯನಿ ಅಂತಾನೆ ಬರೀರಿ. ಯಾಕೆಂದ್ರೆ ಸಮಾಸದಲ್ಲಿ, ಬಹುವ್ರೀಹಿ ಸಮಾಸದಲ್ಲಿ ಸ್ತ್ರೀಲಿಂಗ ಹೇಳಲಿಕ್ಕೆ ಕೆಲವೊಂದು ಜಾಗದಲ್ಲಿ ಆಕಾರ ಬರುತ್ತೆ, ಕೆಲವೊಂದು ಜಾಗದಲ್ಲಿ ಈಕಾರ ಬರುತ್ತೆ. ಸೂತ್ರಗಳಿವೆ, ಎಲ್ಲಿ ಆ ಎಲ್ಲಿ ಈ, ಅದರದ್ದು ನನ್ಗೆ ಜ್ಞಾನ ಇಲ್ಲ, ನನ್ಗೆ ಸ್ಪಷ್ಟವಾಗಿ ಜ್ಞಾನ ಇಲ್ಲ. ಸೊ ಗೈಡ್ ಬುಕ್ ಅಲ್ಲಿ ನೀ ಕೊಟ್ಟಿದ್ರೆ ನಾವು ನೀ ಅಂತಾನೆ ಸ್ವೀಕರಿಸೋಣ, ಮೃಗನಯನಿ ಅಂತಾನೆ ತಗೊಳ್ಳೋಣ. ಆ ಅಂತ ಇದೆ, ಮೃಗನಯನ ಅಂತ ಇದೆ. ಬಟ್ ಭಗಿನಿ ಈ ಅಂತ ಹೇಳಿದ್ರ? ಇಲ್ಲ ಇಲ್ಲ, ನಾನು ಹೇಳಿ ಜನರಲಿ ಮೃಗನಯನಿ ಅಂತ ಅಷ್ಟೇನೆ. ನಾನು ಯಾವ್ದು ನೋಡಿಲ್ಲ, ಬುಕ್ ನೋಡಿಲ್ಲ, ನನಗೆ ಗೊತ್ತಿಲ್ಲ. ಗೈಡನಲ್ಲಿ ಮೃಗನಯನ ಅಂತ. ಯಾಕೆಂದ್ರೆ ಈ ವಿಷಯದಲ್ಲಿ ನನ್ಗೂ ಕನ್ಫ್ಯೂಷನ್. ಆಕಾರ ಸ್ತ್ರೀಲಿಂಗ ತಗೋಬೇಕಾ, ಈಕಾರ ಸ್ತ್ರೀಲಿಂಗ? ಇವಾಗ ಗೈಡ್ ಬುಕ್ ಅಲ್ಲಿ ಆಕಾರ ಇದ್ರೆ ನಾವು ಗೈಡ್ ಬುಕ್ ಪ್ರಕಾರ ತಗೊಳ್ಳೋಣ ಮೃಗನಯನ ಅಂತ. ಬಟ್ ನಾರ್ಮಲಿ ಮೃಗನಯನಿ ಅಂತ ಹೇಳೋದು ವಾಡಿಕೆ. ಹೌದಾ? ಅದು ಹಿಂದಿ ಸೀರಿಯಲ್, ಅದು ಮೃಗನಯನಿ ಅನ್ನೋದು ಹಿಂದಿ ಸೀರಿಯಲ್, ಹಿಂದಿಲಿ. ಒಂದು ಉಪಾಯ ಇದೆ, ಇದರಲ್ಲಿ ಚೆಕ್ ಮಾಡ್ಬೋದು. ಈ ಮೃಗನಯನಿ ಅಂತ ಪದ ಇದೆಯಾ, ಮೃಗನಯನ ಅಂತನಾ? ಜಸ್ಟ್ ಅಲ್ಲದು ನೆಕ್ಸ್ಟ್ ಬರೋದು ವರ್ಡ್ ಮೇಲೆ ಡಿಪೆಂಡ್ ಆಗುತ್ತಲ್ವಾ ಮಹೋದಯ? ಇಲ್ಲ, ಅದು ಮೃಗನಯನಿ ಭಾರತಿ ಅಂತ ಇದ್ರೆ ಆಗ ನಾವು ನಯನಿ ಅಂತ ತಗೋಬೇಕಾ? ಇಲ್ಲ ಇಲ್ಲ, ಸ್ತ್ರೀಲಿಂಗ ಇರ್ಬೇಕಷ್ಟೇ. ಅದು ಭಾರತಿ ಅಂತಾದ್ರೂ ಇರ್ಲಿ, ಕಮಲಾ ಅಂತಾದ್ರೂ ಇರ್ಲಿ, ಆಕಾರ ಲಿಂಗ ಸೇಮ್ ಇರ್ಬೇಕು. ಇವಾಗ ಮೃಗನಯನ ಅಂತ ನೋಡೋಣ ಇದೆಯಾ ಇಲ್ವಾ ಸಾಹಿತ್ಯದಲ್ಲಿ ಅಂತ. ಏನಾದ್ರು ಬಂದ್ರೆ ಇದು ಪ್ರಮಾಣ. ಇದೊಂದ್ಸರಿ ಮೃಗನಯನಿ ಅಂತಾನು ಸರ್ಚ್ ಮಾಡೋಣ. ಮೃಗ ಶಾವಾಕ್ಷಿ ಅಂತಿದೆ, ಮೃಗ ವಿಪ್ರೇಕ್ಷಣಿ ಅಂತಿದೆ, ಮೃಗ ಇವ ಉತ್ಪುಲ್ಲ ನಯನಾ ಅಂತ ಇದೆ. ಸೊ ನಯನಾ ಅಂತಾನೆ ಇದೆ ಸ್ತ್ರೀಲಿಂಗದಲ್ಲಿ. ಸೀತಾಗೆ ನಯನಾ, ಮೃಗೀ ಇವ ಉತ್ಪುಲ್ಲ ನಯನ ಸೀತಾ. ಸೊ ನಯನ ಅಂತೂ ಇದ್ದೇ ಇದೆ. ನಯನಿ ಅನ್ನೋದು ಸರ್ಚ್ ಮಾಡೋಣ ಈಗ. ಲಾಸ್ಟ್ ನಯನಿ ಅಂತ ಇದೆಯಾ ಅಂತ. ನಯನ ಅಂತೂ ರಾಮಾಯಣದಲ್ಲಿ ನಮ್ಗೆ ಕಾಣಿಸಿದೆ. ನಯನಿ ಅನ್ನೋದು ಒಂದ್ಸರಿ ನೋಡೋಣ. ನಯನಿ ಅಂತ ಎಲ್ಲಾದ್ರೂ ಕಾಣಿಸಿದ್ರೆ ಹೇಳಿ. ನಮ್ಗೆಲ್ಲೂ ನಯನಿ ಅಂತ ಕಾಣಿಸ್ತಿಲ್ಲ. ನಯನ ಅಂತ ರಾಮಾಯಣದಲ್ಲಿ ಕಾಣಿಸ್ತಿದೆ, ಮೃಗನಯನ ಅಂತ. ಉತ್ಪುಲ್ಲ, PHULL, ಉತ್ಪುಲ್ಲ ನಯನ ಸೀತಾ, ಉತ್ಪುಲ್ಲ ನಯನ. ರಾಮಾಯಣದಲ್ಲಿ ನೋಡ್ಬೇಕು. ನೈಷಧೀಯ ಚರಿತಂ, ನೈಷಧೀಯ ಎಲ್ಲ ನೈಷಧೀಯ ಚರಿತಗಳೇ ಇದೆ. ಮೃಗೀವ
ಮೃಗೀವೋತ್ಫುಲ್ಲ ನಯನ. ರಾಮಾಯಣ ಶ್ಲೋಕ ಬರಬೇಕು. ಈ ಶ್ಲೋಕ. ಸೊ ನಯನ ಅಂತ ಇದೆ ಬಹುವ್ರೀಹಿ ಸಮಾಸ. ಉತ್ಫುಲ್ಲ ನಯನ ಸೀತಾ, ಅಶ್ರು ಪರಿಪೂತ ನಯನ ಸೀತಾ. So we will take Utpulla Nayana Sita. Upahritah Pashuhu Yasmai Saha. Saha antide. Upahritah Pashuhu. Upahritah Pashuhu. Next, Bahavaha Vignaha Yesham Tani. ಬಹುವಿಘ್ನಃ ಸಹ ಪುತ್ರಃ. ಬಹುವಿಘ್ನಾಹ ನ ಇತರ ತಾನಿ ಅಂತ ಇದೆ ಅಲ್ವಾ? ತಾನಿ ವಿಜ್ಞಾನಿ. ವಿಘ್ನಾಹ ಬಹು ವಿಘ್ನಾನಿ. ಬಹು ಈಗ ಈ ರೀತಿ ವಾಕ್ಯ ಬರುತ್ತೆ. ಅತ್ರ ಬಹುವಿಜ್ಞಾನಿ ಕಾರ್ಯಾಣಿ ಸಂತಿ. ಬಹುವಿಜ್ಞಾನಿ ಕಾರ್ಯಾಣಿ ಸಂತಿ. कार्याणि इति विशेषणं, विशेष्यं पदं. विशेषणं भवति विघ्नानि, यतोहि अत्र नपुंसकलिङ्गं. तर्हि बहवः विघ्नाः येषां तानि बहुविघ्नानि. ಎಂಡಿಂಗ್ ನೀವು ನೋಡ್ಕೊಳ್ಳಬೇಕು. ಪುತ್ರೇಣ ಸಹ ವರ್ತತೆ ಇತಿ. ಸಪುತ್ರಃ. ಇವಾಗ ಸಪುತ್ರಃ ಪುಲ್ಲಿಂಗ ಆಯ್ತು. ಇಫ್ ಯು ವಾಂಟ್ ಟು ಸೇ ಮದರ್ ಇಸ್ ವಿತ್ ದಿ ಸನ್, ಸಪುತ್ರ. ಸಪುತ್ರ. ದಿಸ್ ಪುತ್ರೇಣ ಸಹ ವರ್ತತೆ, ಯು ಕ್ಯಾನ್ ಐದರ್ ರೈಟ್ ಇಟ್ as ಸಪುತ್ರಃ or ಸಪುತ್ರ. ಬೋತ್ ವಿಲ್ ಬಿ ಕರೆಕ್ಟ್. पुत्र्या सह माता वर्तते तदा. किं किं किं? पुत्र्या सह माता वर्तते तदा. तर्हि पुत्री इति विशेषणं वा? विशेष्यं पुत्री भवति किल? समाता पुत्री मात्रा सह वर्तते इति. उत्तरस्याः पूर्वस्याः च दिशोः यदन्तरालम्. उत्तर पूर्वा. अत्र दिक् इति विशेष्यं पदं दिक् इति भवति. दिक्, उत्तरपूर्वा दिक् इति. एवं बहुव्रीहि समासस्य पाठः समाप्तः. अग्रिमः पाठः कः? प्रयोगः वा? स्त्रीप्रत्ययः. स्त्रीप्रत्ययः पूर्वमेव चर्चिताः. अधुना पुनः चर्चितस्य चर्चां कर्तुं समयः नास्ति. यदि कश्चन पाठः अस्माभिः पूर्वं न कृतः, प्रयोगः महोदय, तर्हि श्वः 18th ನಾಳೆ ಮಾಡ್ಬಿಡ್ಬೋದು. 18th. ಸೊ ಟುಮಾರೋ ಲಾಸ್ಟ್ ಪಾಠ ಆಗುತ್ತೆ. ಯಾಕೆಂದ್ರೆ 19th 20th ಆಗಲ್ಲ ಪಾಠ. ಇವಾಗ ನಮ್ಮ ಎಕ್ಸಾಮ್ 21 22 ನ ಬರೀ 22 ನ 21 and 22. ಓ 2 days. ಓಕೆ. ಇದು ಎಕ್ಸಾಮ್ ಸೆಂಟರ್ ವಿದ್ಯಾಪೀಠ. ಹಾಲ್ ಟಿಕೆಟ್ ಅಲ್ಲೇ ಕೊಡ್ತಾರಲ್ವಾ? ಹಾ ಮಹೋದಯ, ಅಲ್ಲೇ ಕೊಡ್ತಾರೆ. ನಾವೇನ್ ತಗೊಂಡ್ ಹೋಗ್ಬೇಕು? ಏನು ಇಲ್ವಾ? ಅಂದ್ರೆ ಬರೀ ನಮ್ ಪೆನ್ನು ಪ್ಯಾಡ್ ಅಷ್ಟೇ? ಪೆನ್ನು ಪ್ಯಾಡ್ ಬ್ಯಾಗ್ ಅಷ್ಟೇ. ಅಲ್ಲಿ ಕೆಳಗೆ ನೆಲದಲ್ಲಿ ಕೂತ್ಕೊಂಡು ಬರೀಬೇಕು ಅಂತಿದ್ರು. ಮ್ಯಾಟ್ ತಗೋಬೇಕು. ಅದು ತರಬಹುದು ಮಹೋದಯ. ಮತ್ತೆ ಇದು ಟೈಮಿಂಗ್ಸ್ ಗೊತ್ತಾ ನಮ್ಗೆ? ಬರ್ತಿದಾರಲ್ಲ, 10 to 12:30. 10 to 12:30. ಓಕೆ. ಆಮೇಲೆ 2 to 2:30 to 5:30. ಬ್ರೇಕ್ ಹೋಗಿ ಬರ್ತೀರಾ? ಇಲ್ಲ, ನಾವು ಇವಾಗ ಹೆಂಗೆ ಊಟಕ್ಕೆ ಡಬ್ಬಿ ತಗೊಂಡ್ಬರ್ಬೇಕು. ಅಲ್ಲಿ ಹತ್ತಿರ ಹೋಟ್ಲಲ್ಲಿ ಹೋಗಿ ಮಠದಲ್ಲಿ